ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्त्रीप्रत्ययप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 22तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 22तमे पाठे सर्वादौ तावत् वयम् अन्तर्वत्पतिवतोर्नुक् इति सूत्रस्थं विशेषं पठितवन्तः। विगतपाठे अस्य अर्थः दृष्टः। अन्तर्वत् पतिवत् इति अनयोः शब्दयोः नुक् इति आगमः भवति, कित्वात् अन्तावयवः भवति, ततः नान्तलक्षणः नीप् तत्र प्रवर्तते इति। ततः परं तत्र उक्तं मूले एव गर्भिण्यां जीवद्भर्तृकायां च प्रकृतिभागौ निपात्येते इति। तत्र अन्तः अस्यां गर्भः, अन्तर अस्ति अस्यां गर्भः इति विग्रहे अन्तःशब्दस्य अधिकरणशक्तिप्रधानतया अस्तिसामानाधिकरण्याभावात् अप्राप्तो मतु निपात्यते इत्युक्तम्। ततः तत्र पतिपत्नी इत्यत्र तु वत्तुं निपात्यते, नाम कस्मिन् नाम द्वयोः अपि शब्दयोः किं किं निपात्यते इति सर्वम् उक्तं, तच्च विस्तरेण पठितम्। अन्तर्वत्नी पतिपत्नी इति उदाहरणद्वयं साधितं। ततः उक्तं प्रत्युदाहरणं तु अन्तः अस्ति अस्यां शालायां घटः इति भवति। अत्र वाक्यमेव भवति। कुतः इति शाला गर्भिणी भवितुं नार्हति, अतः। ततश्च पतिमती पृथिवी, अत्रापि तत्र नाम पति एवं मत् पतिमत् इति शब्दस्य नुक् न भवति इति भावः। यतोहि प्रकृते जीवद्भर्तृकत्वविषयः नास्ति, अतः। तदनन्तरं तत्र सूत्रम् अस्माभिः पठितं पत्युर्नो यज्ञसंयोगे इति। पतिशब्दस्य नकारादेशः स्यात् यज्ञेन सम्बन्धे इति तत्र अर्थः अस्माभिः सूत्रस्य अस्य दृष्टः। वसिष्ठस्य पत्नी इति उदाहरणं दृष्टं, तत् कर्तृकस्य यज्ञस्य फलभोक्त्री इति अर्थः दृष्टः। तत्र दम्पत्योः यज्ञसहाधिकारः भवति इति कृत्वा प्रकृते यज्ञसंयोगः उक्तः इति मूले उक्तम्। तदनन्तरम् अस्माभिः अग्रिमं सूत्रं पठितं विभाषा सपूर्वस्य इति। तत्र तस्य अर्थः दृष्टः। पतिशब्दान्तस्य सपूर्वस्य प्रातिपदिकस्य नो वा स्यात्, नाम नकारः विकल्पेन भवति इति। तस्य अर्थः दृष्टः। गृहस्य पतिः गृहपतिः, क्षन्तव्यः, उदाहरणं दृष्टं। गृहपतिः इत्यपि भवति, गृहपत्नी इत्यपि भवति। तत्र नत्वस्य पक्षे गृहपत्नी, नत्वाभावपक्षे गृहपतिः इति रूपं भवति। ततः अग्रे उक्तम् अनुपसर्जनस्य इति इह उत्तरार्थम् अनुवृत्तम् अपि न पत्युर्विशेषणं किन्तु तदन्तस्य, तेन बहुव्रीहावपि, नाम बहुव्रीहावपि एषा व्यवस्था भवति। अतः दृढः पतिः यस्याः सा
दृढपत्नी इत्यपि भवति, दृढपतिः इत्यपि भवति। तदनन्तरं वृषलः पतिः यस्याः सा वृषलपत्नी इत्यपि भवति, वृषलपतिः इत्यपि भवति इति तत्र अस्मिन् उदाहरणे अस्माभिः विशेषः चर्च्यमानः वर्तते। तत्र नाम बहुव्रीहिः तु न, षष्ठीसमासः वक्तव्यः वस्तुतः। बहुव्रीहिः अपि यद्यपि कर्तुं शक्यते, वृषलः पतिः यस्याः इति, परन्तु षष्ठीसमासः वृषलस्य पत्नी, वृषलपत्नी इत्यपि भवति, वृषलपतिः इत्यपि भवति। यतोहि तत्र मूले अयं विचारः कृतः। तत्र वृषलपत्नी वृषलपतिः इति उक्त्वा तत्र व्याख्यायामपि केचन पूर्वपक्षाः अस्माभिः पठिताः। किञ्च व्याख्यायां गतपाठस्य अन्ते व्याख्यायां याः पङ्क्तयः अस्माभिः लक्षिताः ताः इत्थं वर्तन्ते। तत्र उक्तं व्यस्ते इति, ततः अपि पूर्वम् अथेति आक्षेपारम्भः वर्तते। अस्तु, एकवारं ततः अपि पूर्वं पठामः। वृषलपत्नी इति पातिरक्षति इति पतिः, वृषलस्य पतिः स्त्री इति विग्रहः। अपशूद्राधिकरणे शूद्राणां यज्ञाधिकारनिराकरणात् इह यज्ञसंयोगाभावात् अप्राप्तमेव नत्वं विभाष्यते इति भावः। आक्षिपति अथेति अथ मूले अथ वृषलस्य पत्नी इति व्यस्ते कथमिति चेत् न कथयति आक्षेपारम्भद्योतको अथ शब्दः प्रश्नद्योतकः वा मङ्गलानन्तरारम्भप्रश्नकार्चनेषु अथो अथ इत्यमरः। व्यस्ते इति विग्रहवाक्ये इति, ततश्च सपूर्वत्वात् न प्रकृतसूत्रेण नत्वविकल्पः, यज्ञसंयोगाभावाच्च न पूर्वसूत्रेण। तदेव नाम सूत्रद्वयेनापि अत्र अयं नत्वविकल्पः न प्राप्तः भवति। अतः वृषलस्य पत्नी इति अनुपपन्नम् इत्याक्षेपः इति। इति चेत् न, तत्र समाधानमपि दत्तं। कथयति उक्तम् इत्याक्षिपति चेत् नैतदयुक्तम् इत्यर्थः। पत्नी वेति यज्ञसंयुक्तायां द्विजभार्यां यः पत्नीशब्दः व्युत्पादितः तस्य एव शूद्रस्त्रियामपि अयज्ञसंयुक्तायां पाणिग्रहणाधर्मपुरस्कारेण गौण्यावृत्त्या प्रयोगः, तथा यथा गङ्गायां स्त्रीलिङ्गस्य तीरे प्रयोगः इति व्याख्यायाः इमाः पङ्क्तयः पठिताः। तदेव नाम यज्ञसंयोगः न भवति खलु, वृषलादीनां यज्ञाधिकारः नास्ति खलु, यज्ञाधिकारश्च कुतः नास्ति इति गते पाठे अस्माभिः सकारणम् उक्तं। एभिः कारणैः तेषां कर्मणाम् अज्ञानाभावात् अधिकारो न भवति इति कृत्वा तथा उक्तम्। ततः तत्र उक्तं यत् इतः अग्रे अस्माभिः पठनीयमस्ति। एतावता व्याख्यायाम् उक्तम्। एवञ्च अयम् अस्माकं क्रमे 22तमः पाठः, गतपाठः अत्र प्रवृत्तः। अधुना प्रकरणस्यास्य स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे 23तमः पाठः अग्रे आरब्धो भवति। समीचीनम्। 23तमे अस्मिन् पाठे व्याख्याम् अनुसरामः। कथयति अग्रे उक्तञ्च भाष्ये इति। तुषजकस्य पत्नी इत्युपमानात् सिद्धम् इति। उपमानात् सिद्धं नाम तदेव पत्नी इव पत्नी इत्युपचारात्, तत्र मूले उक्तं खलु, एतादृश उपमानपरकम् उपचारम् आश्रित्य इति।
एवं खलु नाम यथा तस्यापि पत्नी भवति तस्याः यज्ञसंयोगत्वं भवति तद्वत् अत्रापि अयज्ञसंयोगे सत्यपि पाणिग्रहणादिधर्मपुरस्कारेण गौण्यावृत्त्या अयं प्रयोगः क्रियते इति प्रतिपाद्यमानं वर्तते। नाम यथा यज्ञसंयोगादिषु तत्र ब्राह्मणादीनां पत्न्याः संयोगः भवति अथवा पत्न्याः तत्र अन्तर्भावः भवति तद्वत् प्रकृते अपि यज्ञसंयोगः न स्यात् परन्तु तादृशयज्ञतुल्य साक्षात् यज्ञवदेव न तुल्येषु अन्येषु कर्मसु यस्याः संयोगः भवति तादृश्याः अपि तत्र अयं नत्वविकल्पः स्यात् इति ग्रन्थकारस्य अभिप्रायः। उपमानात् सिद्धम् इति च भाष्यवचनमपि अत्र प्रदत्तमेव इति कश्चन विशेषः। एवं यदि न सिद्ध्यति अथवा एवम् अत्र विदुषां मतैक्यम् अथवा अङ्गीकारः नास्ति तर्हि तदर्थम् अन्यः अपि कश्चन उपायः वर्तते। तम् उपायं कथयन्नस्ति ग्रन्थकारः अधुना अग्रे। किं कथयन्नस्ति इति चेत् यद्वेति इति तत्र उक्तं प्रौढिवादमात्रम् इदम् इति। नाम अयं तु कश्चन वादः एव अस्ति। नाम एवं रीत्या वयं पत्नी इत्यत्रापि साधयितुं शक्नुमः इति यदुक्तं सः तु कश्चन वादः वर्तते, प्रौढिवादः वर्तते, एवं खलु। तत्र वस्तुतः तत्र यद्वा इति कथयति तत्र प्रौढी इत्यस्य बहवः अर्थाः भवन्ति। उद्यमः, उद्योगः, अभियोगः, प्रगल्भता, प्रागल्भ्यम्, उत्साहः, अध्यवसायः, एतादृशाः अर्थाः भवन्ति। अतः तत्र कथयति परन्तु प्रौढिवात्रमिदं नैव यद्वा इति प्रौढिवादम् इति उच्यमानं वर्तते। इतः प्राक्तनः यः विचारः उपस्थापितः सः तु तस्य कृते प्रौढीवादमात्रमिति नोच्यमानं वर्तते। यतोहि यद्वा इति उक्त्वा तदनन्तरम् एषा पङ्क्तिः आरब्धा वर्तते ग्रन्थकारेण। अतः समीचीनं कथयति स्त्रियाम् आचारक्विबन्तप्रकृतिकक्विबन्तशब्दाः न सन्ति इति अनुपसर्जनात् इत्यत्र उक्तत्वात्। अनुपसर्जनात् इत्यत्र व्याख्यायां पूर्वपक्षी खण्डितः आसीत् खलु। स्त्रियाम् आचारक्विबन्तप्रकृतिकक्विबन्तशब्दाः न सन्ति एव। अतः तत्र तथापि अत्र कश्चन एवम् उपायः उक्तः। अतः प्रौढिवादमात्रम् इदं वर्तते इति भावः। नाम कश्चन उत्साहः एव अयं वर्तते। उत्साहः नाम एवमपि प्रकारान्तरेण भवितुम् अर्हति। वस्तुतः भाष्यादिषु तथा व्यवस्था न दृश्यते इत्युच्यते। परन्तु किमुच्यते मूले द्रष्टव्यं यद्वा आचारकुइबन्तात् कर्तृकुइब एवं खलु। नाम अत्र पत्नी इव आचरति, पत्नी इव आचरति इत्यस्मिन् अर्थे पत्नी इति शब्दात् क्विप् प्रत्ययः कर्तृर्थे। एवं खलु पत्नी इव आचरति पत्नी। अत्र आचारकुवि यः विहितः आदौ सः तेन कुपा अस्य धातुत्वं सनादिधातुत्वं सम्पद्यते। पुनः अस्मात् कर्तृर्थे क्विप् प्रत्ययः विधीयते। स च कृतप्रत्ययः भवति। कर्तृर्थे क्विपि सति तत्र पत्नी इव आचरति पत्नी इति रूपं सिद्धं भवति। नाम यथा तत्र ब्राह्मणादीनां पत्न्यः आचरन्ति तद्वत् एषापि आचरन्ति वर्तते इति अर्थः तत्र अवगतो भवति। सम्यक्।
ततः अग्रे उच्यते सपूर्वस्येति किमिति। नैव, परन्तु आदौ मूले इतोपि उक्तवान् खलु किम् अस्मिंश्च पक्षे पत्न्यौ पत्न्यः इति यं विषये विशेषः इति। नाम द्विवचने बहुवचने च अत्र इयं भविष्यति इति भावः। जिष्णुधातुभ्रुवां योर्यं अचिपरतः एवं अत्र पत्न्यौ पत्न्यः एवं रीत्या रूपाणि भविष्यन्ति, न तु पत्नी पत्न्यौ पत्न्यः इति वक्तुं, नाम नदीवत् रूपाणि न भविष्यन्ति इति भावः। समीचीनं। कुतः? यतोहि आचारकुबन्तमादाय धातुत्वं खलु अस्य सम्पन्नम्, अतः तच्च अचिह्नुधातु इत्यादिषु अपेक्षितमेव। अतः अयं व्यत्यासः अत्र अग्रे विभक्तिषु दृश्यते इति भावः। समीचीनम्। ततः अग्रे कथयति सपूर्वस्य किं मूले उक्तं खलु गवां पतिः स्त्री कथयति प्रातिपदिकविशेषणतया पतिशब्दस्य तदन्तलाभे सति पतिशब्दान्तस्य सपूर्वत्व अव्यभिचारात् सपूर्वस्य किं सपूर्वस्य इति किमर्थमिति प्रश्नः। एवं खलु नाम प्रातिपदिकात् तत्र सूत्रे पठितं खलु विभाषा सपूर्वस्य इत्यस्य पाठस्य प्रयोजनमेव किम् अस्ति इत्युच्यते वा न वा? सपूर्वस्य इत्यस्य प्रयोजनमेव कुतः? एवं खलु यतोहि तत्र विषयः अपि उक्तः, नाम प्रातिपदिकविशेषणतया पतिशब्दस्य तदन्तलाभः पत्यन्तार्थलाभः लप्स्यते एव खलु। एतदर्थं कुतः गवां पतिः स्त्री नाम यत्र पतिशब्दः सपूर्वः नास्ति, नाम तस्मात् पूर्वं यत्किमपि पदं पदान्तरं वा नास्ति। एवं खलु तत्र नत्वविकल्पः अयं न स्यात्। अतः गवां पतिः स्त्री इत्यपि अस्ति, गवां पत्नी स्त्री इति अपि यथा न स्यात्। तदर्थं तत्र सपूर्वस्य इत्युक्तम् इति भावः। कथयति स्वामिनी रक्षित्री वेत् इत्यर्थः इति। तदा तत्र स्वामिनी इति वा तदेव, अथवा रक्षां करोति या सा इति वा अर्थः तत्र ज्ञातः भवति इति भावः। एवं खलु। अपि च रक्षकार्थे अयं पतिशब्दः त्रिलिङ्गी भवति, नाम सर्वस्मिन्नपि लिङ्गे भवति। एवं खलु भर्त्रादिषु अर्थेषु तु तावत् पुल्लिङ्गत्वम् अस्य श्रूयते। समीचीनं। ततः कथयति असमस्तत्वात् गवाम् इत्यस्य न पूर्वावयवत्वम् इति भावः। नाम गवां पतिः स्त्री इत्यत्र गवाम् इति यत् पूर्वपदं वर्तते तस्य पूर्वावयवत्वं नास्ति इति उक्तं। ततः अग्रे यद्यपि यत्र सङ्घाते पूर्वभागः पदं तत्र चेत् प्रातिपदिकसंज्ञा भवति तर्हि समासस्य एव इति कृतद्धितसमासाश्च इति सूत्रपठनवेलायां तत्र षड्लिङ्गप्रकरणे अस्माभिः दृष्टं खलु। एवं खलु इति नियमेन गवां पतिः इति समुदायस्य पत्यन्तत्वे अपि प्रातिपदिकसंज्ञाभावादेव नत्वविकल्पो न भवति। एवं खलु वा न वा? नाम प्रातिपदिकसंज्ञा नास्ति, अतः नत्वविकल्पः कथं वा प्राप्तः भवति? तन्नियमं पुरस्कृत्य नाम यत्र सङ्घाते पूर्वभागः पदं तत्र चेत् प्रातिपदिकसंज्ञा तर्हि समासस्य एव भवति इति भावः। नत्वं विधेयं यदि तर्हि पत्यन्तत्वं कथञ्चित् तस्य प्रातिपदिकत्वं खलु अपेक्षितं भवति, परन्तु अत्र तु समासः नास्ति। कथयति तथापि गवां पतिः इत्यत्र पतिशब्दस्य एव व्यपदेशिवत्वेन तदन्ततया नत्वविकल्पप्राप्तौ तन्निवृत्त्यर्थं सपूर्वस्य इति वचनम् इति भावः। व्यपदेशिवद्भावः इत्यस्ति खलु। व्यपदेशिवदे कस्मिन् आद्यन्तपदे कस्मिन् इत्यत्र पठितं खलु। व्यपदेशिवदे कस्मिन् पतिशब्दः तस्य एव व्यपदेशिवद्भावेन अन्त्यत्वेन लभ्यते।
तर्हि पतिशब्दस्य एव अन्त्यत्वेन यदि पतिशब्दः लभ्यते तर्हि तु विकल्पेन न त्वमत्र स्यात्। गवां पत्नी स्त्री इत्यपि स्यात्, एवं खलु। तद्वारणाय सपूर्वस्य ग्रहणं कृतमस्ति इति भावः, एवं खलु। परन्तु इदमपि अत्र अग्रे तत्र खण्डनं क्रियमाणम् अस्ति। उच्यते वस्तुतस्तु व्यवदेशिवद्भावो प्रातिपदिकेन इत्यपि कश्चन नियमः। व्यवदेशिवद्भावः अप्रातिपदिकेन एव, नाम प्रातिपदिकं व्यवदेशिवद्भावो न प्राप्नोति, भावं न प्राप्नोति। प्रातिपदिकैकदेशः वा कश्चन व्यवदेशिवद्भावं प्राप्नोति इति निषेधात् इह केवलपतिशब्दस्य पतिशब्दान्तत्वाभावादेव अत्र निषेधः अस्ति भोः प्रातिपदिकमिदम्, अतः व्यवदेशिवद्भावो प्रातिपदिकेन इति अत्र एतेन व्यवदेशिवद्भावस्य प्रातिपदिकविषये निषेधे सति पतिशब्दः पत्यन्तः न लभ्यते। उक्तं नत्वविकल्पनिवृत्तिसिद्धेः, नाम नत्वविकल्पस्य निवृत्तिः जायते एव खलु सपूर्वस्य इति स्पष्टार्थमित्याहुः। अतः सपूर्वस्य इति प्रकृते स्पष्टार्थम् एव वर्तते इति आहुः इति कथितवन्तः इति भावः, एवं खलु इति अस्ति कश्चन अत्र विशेषः। समीचीनम्। इदानीं वयं तत्र अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रम् अत्र वर्तते नित्यं सपत्न्यादिषु इति। नित्यमिति क्रियाविशेषणं भवति सपत्न्यादिषु। सपत्न्यादिषु इति सप्तम्यन्तं पदं भवति, सप्तमी विभक्तेः बहुवचनान्तं भवति। तत्र सपत्नी आदिः येषां ते सपत्न्यादयः तेषु सपत्न्यादिषु इत्येवं विग्रहः उच्यते। बहुव्रीहिः समासः अत्र भवति। स्त्रियाम् इति अनुवर्तते, किञ्च संख्याव्ययादेर्ङीप् इत्यतः ङीप् इत्यनुवर्तते। पत्युर्नो यज्ञसंयोगे इत्यतः पत्युः नः इति च अनुवर्तते। व्याख्याता कथयति विषयसप्तम्येषा, नाम एषा विषयसप्तमी अस्ति भोः इति। का? नित्यं सपत्न्यादिषु इति कथयति सपत्न्यादिविषये तत्सिद्ध्यर्थं नित्यं नत्वम् इत्यर्थः। एवं खलु। सपत्न्यादिविषये तत्सिद्ध्यर्थं नित्यं नत्वं भवति। मूले तु एतावदेव उक्तं, किं पूर्वविकल्पापवादः इति। एवं खलु। तत्र कथयति व्याख्याता विभाषा सपूर्वस्य इति विकल्पस्यापवादः इत्यर्थः। कथयति आरम्भसामर्थ्यादेव नित्यत्वे सिद्धे नित्यग्रहणं स्पष्टार्थम्। एवं खलु। सूत्रारम्भसामर्थ्यादेव नित्यत्वं सिद्धं भवति खलु, तथापि नित्यग्रहणं कृतं वर्तते, तत् स्पष्टार्थमेव कृतं वर्तते। सम्यक्। तत्र सपत्न्यादयः इति कश्चन गणः वर्तते, सपत्न्यादिः इति कश्चन गणः वर्तते वा इति द्रष्टव्यम्। अत्र सपत्न्यादिगणे वस्तुतः तदेव पतिशब्दात् पूर्वम् अथवा तदेव पत्नीशब्दात् पूर्वं ये शब्दाः भवन्ति समानादयः ते एव परिगणिताः दृश्यन्ते। यथा समान, एक, वीर, पिण्ड, श्व, भ्रातृ, पुत्रा इति एते शब्दाः अत्र दृश्यन्ते। समीचीनं। तत्र कथयति व्याख्याता कथयति, किं कथयति चेत्
ननु समानः पतिः यस्याः सा सपत्नीति वक्ष्यति। सम्यक् इति प्रयोगः वक्ष्यते। तत्र समानशब्दस्य सभावः अनुपपन्नः। नाम समानशब्दस्य स्थाने स इति आदेशः खलु कर्तव्यः। सः कथं भवेत्? कथं भवेत् नाम कुतः एषः आक्षेपः अथवा कुतः एषा शङ्का इति चेत् अतः सदृशपर्यायेण सह शब्देन सदृशपर्यायेण सह शब्देन एव बहुव्रीहिः आश्रयणीयः इति। नाम समानः पतिः यस्याः इति एवं न वक्तव्यं, सः पतिः यस्याः इति वक्तव्यं। कथयति? एवञ्च वोपसर्जनस्य इति वैकल्पिकः समासः। नाम यदि एवम् आश्रीयेत तर्हि वोपसर्जनस्य इत्यनेन विकल्पेन सः स्थाने स इति आदेशः स्यात्। तथा चेत् सपत्नी इति रूपं तु स्यादेव, पक्षे सह पत्नी इत्यपि रूपं स्यात् इति समस्यायां जातायां तत्र अथवा जिज्ञासायां जातायां ततः कथयति समानस्येति इति। एवं खलु मूले उक्तं समानस्य स्वभावः अपि निपात्यते इति। नाम समानशब्दस्य स्वभावः अपि अत्र सूत्रे निपात्यते इति। सपत्न्यादिषु गणेषु सपत्न्यादिगणे पठितेषु शब्देषु यत्र स इति श्रूयमाणः वर्तते सः समान इति शब्दस्य स्थाने निपातितः वर्तते इति भावः। सम्यक्। इत्यतः आह समानस्येति इति तत्र उक्तं समानस्य स्वभावोऽपि निपात्यते इति उक्तमेव। अस्तु कथयति इह गणे तत्र व्याख्याता स्वयमेव पठन् अस्ति गणपाठम्। इह गणे समान एकवीरभ्रातृपुत्र इति समानादयः पठिताः। कथयति अतः समानशब्देन एव बहुव्रीहिः उचितः इति भावः। नाम सूत्रकारेण स्वयमत्र समानशब्दः पठितः वर्तते, अतः समानशब्देन एव अत्र बहुव्रीहिः पठनीयः इति भावः। सम्यक्। अग्रे च कथयति तस्य च निपातनादेव नित्यं स्वभावः इति भावः। एवं खलु समानः पतिरिति मूले उदाहृतं खलु समानः पतिरिति यस्याः समानः पतिर्यस्याः सा सपत्नी इति अस्ति। समान तदेव अत्र स्वभावः निपातितश्च। सम्यक्। अपि च इकारस्य स्थाने नकारादेशः भवति इति तु उक्तमेव खलु इति नोक्तं तत्र मूले नोक्तं, परन्तु सः सूत्रार्थः अस्माभिः अवगन्तव्यः। सपत्नी इत्यादयः ये शब्दाः वर्तन्ते तत्र इकारस्य स्थाने नकारादेशः नाम पतिशब्दः भवति, तस्य नकारादेशः निपात्यते, इतोपि निपातनवशादेव सिद्ध्यति इति भावः। कथयति व्याख्याता इह समानशब्दः एकपर्यायः, पतिशब्दस्तु विवाहनिबन्धनभर्तृशब्दपर्यायः इति। नाम यः उद्वहति विवाहं करोति यः तादृशः पतिः अत्र पतिशब्देन विवक्षितः वर्तते इति भावः। अतः सपत्नी इति रूपम् अत्र सिद्धं भवति। समानः नाम एकः एव पतिः यस्याः वर्तते, समानः एव पतिः यस्याः वर्तते इति। अग्रे अस्ति वीरपत्नी इति मूले अस्ति वीरपत्नी। सम्यक्। तत्र विग्रहः वीरः पतिः यस्याः इति विग्रहः। ततः सपत्न्यादित्वा नत्वम् इति। एवं खलु अतः अत्रापि नत्वं भवति इति भावः। नत्वस्यापि निपातनमेव अस्ति अत्र वीरपत्नी इति इत्यस्ति कश्चन विशेषः। तर्हि तदेव पतिशब्दस्य नत्वसन्दर्भे अत्र अवधानं कर्तव्यं। नाम सपत्न्यादिगणे पठिताः सन्ति ये शब्दाः, तेभ्यः शब्देभ्यः तत्र तेषां शब्दानाम् अत्र नित्यता एव भवति, विकल्पो नास्ति इति भावः। इति अयं कश्चन विशेषः नित्यं सपत्न्यादिषु इति सूत्रगतः भवति। अधुना तावत् वयम् अग्रिमं सूत्रं पठामः। अग्रे सूत्रं वर्तते पूतक्रतोरै च इति।
सूत्रे पूतक्रतोः इति एकं पदं वर्तते, षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तम् इदं भवति। व्याख्याता कथयति ऐ इति लुप्तप्रथमाकं, नाम अत्र प्रथमा वर्तते, सा लुप्ता वर्तते इति भावः। तत्र तदेव स्त्रियाम् अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च सङ्ख्याव्ययादेर्ङीप् इत्यतः ङीप् इत्यादिकं सर्वम् अनुवर्तते। तत्र व्याख्याता कथयति पूतक्रतुशब्दात् स्त्रियां ङीप् स्यात् प्रकृतेः ऐकारः अन्तादेशश्च इत्यर्थः। मूले किमुक्तं? तत्र अस्य स्त्रियाम् ऐ आदेशः ङीप् च, नाम अस्य नाम कस्य? पूतक्रतु इति यः शब्दः वर्तते, पूतक्रतोः ऐ इत्युक्तं खलु, नाम पूतक्रतु इति यः शब्दः वर्तते तस्य इत्यर्थः। स्त्रियां ङीप् इति प्रत्ययः भवति। प्रकृतिः या वर्तते, प्रकृतिः का भवति? पूतक्रतु इति भवति। तस्याः ऐकारान्तादेशः, नाम अन्ते पूतक्रतु इत्यत्र यः उकारः वर्तते तस्य उकारस्य स्थाने ऐ इति आदेशो भवति इति भावः। समीचीनम्। ततश्च इयं त्रिसूत्री इति मूले किं उक्तम्? इयं त्रिसूत्री पुंयोग एवेष्यते। इयं त्रिसूत्री नाम का? पूतक्रतौरै च इति सूत्रम् इतः पूर्वं पठितं नित्यञ्चपत्न्यादिषु इति सूत्रं, किञ्च ततः अपि पूर्वं पठितं विभाषासपूर्वस्य इति कथयति व्याख्याता। वार्तिकमिदं, नाम वार्तिकस्य एषः विषयः तत्र उक्तः वर्तते ग्रन्थकारेण मूले। वार्तिकत्वेन निर्देशः अपि कृतः वर्तते। इयं त्रिसूत्री पुंयोगे एवेष्यते, वार्तिकसङ्ख्यापि प्रदत्ता वर्तते। व्याख्याता कथयति पूतक्रतोः इत्यादि सूत्रत्रयं पुंयोगात् स्त्रियां वृत्तावेव इत्यर्थः। नैव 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 नैव, मया असङ्गतम् उक्तं, मया विपरीतम् उक्तं। मया इतः प्राक्तनं सूत्रद्वयं सङ्कलितम् अत्र, तथा न। पूतक्रतोरै इत्यतः आरभ्य पूतक्रतोरै च इति वृषाकप्यग्निकुसिदानामुदात्तः इति, किञ्च मनोरौवा इति च अग्रे पठिष्यते सूत्रं यत् तत्। एतानि यानि त्रीणि सूत्राणि वर्तन्ते, तानि यानि त्रीणि सूत्राणि तत्र पुंयोगे एव अपेक्षितानि, पुंयोगे एव इष्यन्ते, नाम एतैः यद् विधानं क्रियते इति भावः। पूतक्रतोरे व्याख्यात्र उक्तं खलु, पूतक्रतोरित्यादिसूत्रत्रयं पुंयोगात् स्त्रियां वृत्तौ एव इत्यर्थः, स्त्रियां वृत्तौ एव भवति इति भावः। समीचीनम्। ततः उदाहरणं पूतक्रतायी अस्ति खलु मूले, पूतक्रतोः स्त्री पूतक्रतायी इति। व्याख्याता कथयति पूतः क्रतुः, क्रतुः नाम यज्ञः, पूतः क्रतुः येन सः पूतक्रतुः इति, तस्य स्त्रीत्यर्थे ङीप् इति भावः खलु। स्त्री इत्येतस्मिन् अर्थे ङीप् प्रत्ययो भवति। तकाराद् उकारस्य ऐकारः, पूतक्रतु इत्यत्र नाम ङीप् अपि जातः, पुनः प्रकृतेः ऐकारः भवति इत्युक्तं खलु, अतः उकारस्य स्थाने ऐ, तर्हि किमायातं? पूतक्रतै ई, तस्य आयादेश इति भावः। ऐ इत्यस्य स्थाने आय इति भवति। पूतक्रत् आय ई, पूतक्रतायी इति रूपं तत्र भवति। सम्यक्। अग्रे कथयति पुंयोग इत्यस्य प्रयोजनमाह ययेति, नाम वार्तिकेन वार्तिककृता उक्तं खलु, पुंयोग एवेष्यति, पुंयोगे एव इष्यते इति
एवं खलु अग्रे गच्छति ययेति यया तु क्रतवः पूताः स्यात् यया तु क्रतवः पूताः स्यात् पूतक्रतुरेव सा नाम सा पूतक्रतुरेव स्यात् इति भावः एवं खलु यया क्रतवः पूताः नाम पवित्रीकृताः सा तु पूतक्रतुः इत्येव यतो पुंयोगः अत्र नास्ति वा न वा पुंयोगे सत्येव एतत् त्रिसूत्री प्रवर्तते इति अतः एव पूतक्रतोः स्त्री पूतक्रतायी इति एवं रीत्या तत्र विग्रहः अस्माभिः कृतः इति अयं विशेषः अस्मिन् पाठे अत्र भवति क्षन्तव्यम् अस्मिन् सूत्रे वार्तिके च अत्र भवति इदानीं वयम् अग्रिमं सूत्रम् अत्र पठामः अग्रिमं च सूत्रं वर्तते एवं वृषाकप्यग्निकुसितकुसिदानामुदात्तः इति तत्र वृषाकप्यग्निकुसितकुसिदानाम् इति एकं पदं वर्तते उदात्तः इति च अपरं पदं वर्तते कथं विग्रहः वृषाकपिश्च अग्निश्च कुसितश्च कुसिदश्च कुसिदानाम् इत्युक्तं खलु कुसिदश्च वृषाकप्यग्निकुसितकुसिदाः तेषां वृषाकप्यग्निकुसितकुसिदानाम् एवं खलु इति इतरेतरयोगद्वन्द्वसमासः भवति उदात्तः इति प्रथमान्तं भवति प्रथमाविभक्तेः एकवचनान्तं भवति समीचीनं ततः तत्र व्याख्याता कथयति ऐ च इत्यनुवर्तते वृषाकप्यग्नि ऐ च इत्यनुवर्तते मूले किमपि उक्तं वा ऐ च एवम् ऐ इति च अनुवर्तते इति भावः एवं पूतक्रतौ रयि च इत्येतस्मात् सूत्रात् अनयोः द्वयोः अनुवर्तनं भवति इति भावः तदाह येषामिति उक्तं खलु तत्र सूत्रार्थः मूले येषाम् उदात्तः ऐ आदेशः स्यात् ङीप् च ऐ इति आदेशो भवति ङीप् अपि भवति इति भावः वृषाकपायी इति मूले उक्तं वृषाकपेः स्त्री वृषाकपायी इति भवति कथयति ङीप् एतेनैव ङीप् प्रकृतेरुदात्तः एकारः अन्तादेशः इति व्याख्यातः वृषाकपायि वृषाकपि इति खलु शब्दः वृषाकपि इत्यत्र यः इकारः तस्य इकारस्य स्थाने ऐ इति आगच्छति वृषाकपयि इ तस्य ऐकारस्य स्थाने आयादेशः वृषाकप् आय इ वृषाकपायि सुप्रत्ययः तस्य च हर्ङ्यादिना लोपः वृषाकपायि इति रूपं भवति सम्यक् व्याख्यातः तस्य आयादेशः अस्माभिः कृतः एव अग्रे तस्य ऐकारस्थानिकत्वात् तदाकारोऽप्युदात्तः उदात्तः इत्युक्तं खलु सूत्रेव उक्तं खलु वृषाकप्याग्निकुसितकुसिदानाम् उदात्तः इत्युक्तम् अतः तत्र यः आयादेशः कृतः तस्य यः आकारः वर्तते सः ऐकारस्थानिकत्वात् नाम ऐकारस्य स्थाने आगतः इति कृत्वा स्थानिवद्भावेन सः आकारोऽपि उदात्त एव वर्तते इति भावः इति तत्र उक्तम् ततः
अग्रे व्याख्याता कथयति अनुदात्तं पदमेकवर्जम् इति अवशिष्टानाम् अचाम् अनुदात्तत्वम् इति। एवं खलु तत्र स्वरप्रकरणे अस्माभिः इदं सूत्रं तत्र पठिष्यते। अनुदात्तं पदमेकवर्जम् इति तत्र उच्यते। अर्थात् तत्र तन्नाम यत्र अन्यः स्वरः उदात्तः स्वरितः वा विधीयते तत्र अनुदात्तं पदम् एकं वर्जयित्वा भवति इति। तम् एकम् उदात्तं स्वरं वर्जयित्वा अनुदात्तं भवति इति भावः इति तेन उच्यते। एवं खलु। अतः तत्र कथयति उदात्त इति किम्? उदात्तः इति कुतः उच्यते? कथयति लघावन्ते द्वयोश्च बफशो गुरुः इति वृषाकपिशब्दः मध्योदात्तः। नाहमिन्द्राणि रारण सख्युर्वृषाकपेः इति यथा इति। अत्र उदात्तः इति किम् इति पृच्छ्यते खलु। नाम उदात्तविधानं सूत्रे कुतः कृतं वर्तते? वृषाकप्यग्नि इति सूत्रे इति एतेन सूत्रेण उदात्तविधानं कुतः क्रियते? का वा आवश्यकता आपतिता उदात्तविधानस्य? तत्र इदं फिट् सूत्रं वर्तते किं यद्व्याख्यात्रा चर्चितं वर्तते किं लघावन्ते द्वयोश्च बह्वशो गुरुः इति। अस्य सूत्रस्य अर्थः व्याख्यात्रा एव उच्यमानः वर्तते। आदौ तु कथयन्नस्ति लघावशान्ते द्वयोश्च बह्वशो गुरुः इति वृषाकपि शब्दो मध्योदात्तः। नाम एतेन फिट् सूत्रेण, फिट् सूत्राणि च अस्माभिः अग्रे पठिष्यन्ते। कथयति एतेन फिट् सूत्रेण वृषाकपिशब्दः मध्योदात्तः। नाम वृषाकपिशब्दः यः वर्तते सः मध्योदात्तः वर्तते। नाहमिन्द्राणि रराण इति तत्र उदाहरणमपि ददाति। सख्युर्वृषाकपेः इति उदाहरणेषु तथा मध्योदात्तत्वं श्रूयते। इदानीम् अस्य सूत्रस्य अर्थं कथयति यत् सूत्रम् अत्र उक्तं खलु लघावशान्ते द्वयोश्च बह्वशो गुरुः। एतत् सर्वम् अस्माभिः किमर्थं श्रूयमाणं वर्तते? यतोहि प्रकृतसूत्रे उदात्तग्रहणं किमर्थं कृतं वर्तते तस्य अवगमनम् अपेक्षितं। तस्य च अवगमनाय प्रकृते अस्य सूत्रस्य नाम लघावन्ते द्वयोश्च बह्वशो उदात्तः इत्यस्य अर्थः एषः ज्ञेयः भवति। कथयति अन्ते एकस्मिन् लघौ सति। अन्ते यदि कश्चन एकः लघुः वर्तते तदा द्वयोर्वा लघ्वोः सतोः तत्र द्वौ वा लघु यदि भवतः तर्हि पूर्वः बह्वचकस्य गुरुः उदात्तः स्यात्। एवं खलु बह्वचकस्य पूर्वः गुरुः उदात्तः भवति इत्युच्यते। पुनः पठामः अन्ते एकस्मिन् लघु सति द्वयोर्वा लघ्वोः सतोः नाम द्वौ वा तत्र लघु यदि भवतः तर्हि पूर्वः बह्वचकस्य गुरुः नाम बह्वचकः शब्दः अपेक्षितः तस्य तादृश अन्ते विद्यमानस्य लघुवर्णात् प्राक्तनस्य अथवा द्वयोः लघ्वोः सतोः प्राक्तनः यः भवति तस्य बह्वचकस्य गुरुत्वं भवति। नाम गुरुः उदात्तः स्यात् नाम तस्य गुरुवर्णः उदात्तः भवति इति भावः। वृषाकपिशब्दे तथैव अस्ति खलु। वृषाकपि अन्ते स्वरद्वयं लघुत्वं भजते। कपि इत्यत्र इकारः अपि कपि इत्यत्र इत्येतस्मिन् शब्दे पि इति यः वर्तते तस्य इकारोऽपि क इति यः वर्तते तत्र अकारः अपि। सम्यक् उदात्तः स्यात् इति तदर्थः नाम इति तस्य अर्थो भवति इति। सम्यक् ततश्च षकारात् आकारस्य उदात्तत्वे षकारात् अकारः नाम वृषा षकारात् परतः आकारः अस्ति खलु यतोहि तस्मात् परतः स्वरद्वयं तत्र लघु वर्तते
अतः लघावन्ते द्वयोश्च बह्वशः उदात्तः। बह्वशः इति प्राचीनानाम् अश् इति अच् इत्येतस्य नाम भवति। अतः बह्वशः गुरुः इति तत्र एतस्य बह्वचः गुरुः इति अवगन्तव्यं। सम्यक्। षकारात् आकारस्य उदात्तत्वे अनुदात्तं पदमेकवचनमिति अवशिष्टानाम् अचाम् अनुदात्तत्वमिति स्थितिः। एवं खलु। आकारः उदात्तः, अवशिष्टाः सन्ति ये ते तु अनुदात्ताः भवन्ति। कथयति तथा च पकारात् इकारस्य अनुदात्तत्वात्। तर्हि अवशिष्टेषु पकारोत्तरवर्ती इकारोऽपि वर्तते खलु। अतः तस्य अनुदात्तत्वात् तत्स्थाने ऐकारः अनुदात्तः स्यात्। तस्य स्थाने ऐकारः इति अनुदात्तसंज्ञकः भवति इति उच्यते। समीचीनं। तर्हि सः नापेक्षितः, सः तु उदात्तः एव अपेक्षितः, तदेव कथयति। ततश्च तदादेशभूता आयादेश आकारस्यापि अनुदात्तत्वं स्यात्। यदि फिट् सूत्रस्य प्रवृत्तिः स्यात् तर्हि अतः अत्र उदात्तत्वविधिः। अतः कृत्वा एव अत्र उदात्तविधिः अपि उच्यते, नाम उदात्तविधानमपि उच्यते। वृषाकप्यग्निकुसितकुसितानाम् उदात्तः इत्यपि उच्यते इति। समीचीनम्। ततः अग्रे अत्र सूत्रार्थः क्षन्तव्यः। तत्र उदाहरणम् उच्यते अग्रिमं। वृषाकपायी इति तु साधितं खलु, परन्तु ततः पूर्वं मूले अपि द्रष्टव्यं। किं कथयति? वृषाकपेः स्त्री वृषाकपायी। अग्रे किम् उक्तं? हरविष्णु वृषाकपी इत्यमरः। हरस्यापि नाम वर्तते, विष्णोः अपि नाम वर्तते। कः? वृषाकपिः इति अमरकोशकारेण उक्तम्। वृषाकपायी श्रीगौर्योः नाम वृषाकपायी इति श्रियः अपि नाम भवति, गौर्याः अपि नाम भवति इति भावः। वृषाकपि इत्येतस्य च तत्र रूपसिद्धिः, नाम तत्र वृषकपि इति भवति खलु। तत्र षकारोत्तरवर्ती यः अकारः वर्तते तस्य दीर्घः भवति। अन्येषामपि इति दीर्घः नाम उणादिव्यवस्थया तथा भवति। वृषः कपिः अस्य एवं विग्रहः उच्यते। तत्र उणादिव्यवस्थयैव षकारोत्तरवर्ती यः अकारः वर्तते तस्य दीर्घः भवति। कदाचित् उणादिप्रपञ्चनवेलायाम् इदं पठ्येत भवतु। अग्रे किं कथयति चेत् व्याख्याता अग्नायीति मूले उक्तं खलु। अग्नायी यतोहि तत्र वृषाकपि अग्निमः शब्दः कः अस्ति? अग्नि इति। व्याख्याता कथयति अग्निर्मूर्धः इत्यादौ अग्निशब्दः अन्तोदात्तः। सम्यक्। ततः ङी अन्तोदात्तात् अग्नि इति शब्दात् ङी प्रत्ययो भवति। कथयति प्रकृतेः ऐकारान्तादेशः। अग्नि इत्यत्र यः इकारः वर्तते तस्य इकारस्य स्थाने ऐ इति भवति। अग्नै इ कथयति स च भवन् आन्तर्याद् उदात्त एव भवति इति। उदात्तः एव भवति। सम्यक्। अतः तत्र का स्थितिः जाता इति चेत् अग्नै इ आयादेशः अग्न आय इ अग्नायी इति भवति। कथयति अतस्तदादेश आयादेशाकारस्य उदात्तत्वसिद्धेः उदात्तः इत्येतद् अग्निशब्दे अन्वयं लभते प्रयोजनाभावात् इति। सकृत् पुनः पठनीयम्। अग्निमूर्धः इत्यादौ अग्निशब्दः अन्तोदात्तः अस्तु। ततो ङी प्रकृतेः एकारः अन्तादेशः स च भवन् आन्तर्यात् उदात्तः एव भवति इति। इकारस्य स्थाने क्रियते खलु एषः ऐकारः, अतः उदात्तः एव भवति। अतस्तदादेश आयादेशाकारस्य नाम तस्य स्थाने आयादेशः यः क्रियते सोऽपि उदात्तः एव भवति। कथयति उदात्तत्वसिद्धेः उदात्तः
इत्येतद् अग्निशब्दे अन्वयं न लभते प्रयोजनाभावात्। ओह्, एवम् एवम् एवं नाम सूत्रे उदात्तशब्दः यः उक्तः सः अग्निशब्देन सह न सम्बध्यते, तत्र अन्वयः नास्ति। यतोहि प्रकारान्तरेणैव अत्र उदात्तत्वं भवति खलु। अग्निमूर्धः इत्यादिषु अग्निशब्दः अन्तोदात्तः एव अस्ति। अतः अत्र पुनः ङीपसंनियोगशिष्टत्वेन ऐत्वे तदेव ऐत्वविधानसमये अत्र उदात्तत्वस्य वक्तव्यस्य अपेक्षैव नास्ति इति भावः। समीचीनम्। अग्नि इति शब्दात् अनन्तरं शब्दः वर्तते सूत्रे कुसित इति। कुसित कुसिद इति रूपद्वयम् इति शब्दद्वयं तत्र वर्तते। तस्य उदाहरणद्वयं मूले प्रदत्तं। किं? कुसितायि इति एकमस्ति। किं? कुसितायि, अपरञ्च कुसिदायि इति च वर्तते। सम्यक्। तत्र व्याख्याता कथयति कुसिदे अव्युत्पन्नप्रातिपदिके देवताविशेषस्य नामधेये फिट् स्वरेण अन्तोदात्ते। एवं खलु? फिट् स्वरेण अन्तोदात्तत्वम् अनयोः वर्तते। सम्यक् कथयति। ततो ङीष् अर्थात् कुसित ई, क्षन्तव्यः, ङीष् इति न ङीप्, कुसिद ई। अपि च प्रथमः वर्तते खलु तत्र कुसित ई, कुसित ई, कुसिद ई इति आगच्छति स्थितिः। ऐकारश्च अन्तादेशः। तर्हि का स्थितिः जाता उभयत्र? कुसितै ई, कुसिदै ई। कथयति स च भवन् आन्तर्यात् उदात्तः एव। नाम सः ऐ इति आदेशः उदात्तः एव भवति। कुतः? कुसिद शब्दयोः अपि उदात्तः इत्यस्य नान्वयः इति वृत्त्यादिग्रन्थेषु स्थितम्। अत्रापि उदात्तः इति न सम्बध्यते इति वृत्त्यादिग्रन्थेषु, नाम काशिकादिषु तत्र प्रतिपादितं वर्तते इति भावः। अतः कुसित ई इत्यवस्थायां कुसित इत्यत्र तकारोत्तरवर्ती यः अकारः वर्तते तस्य ऐ, कुसितै ई, कुसिदै ई आयादेशः, कुसिताय ई, कुसिदाय ई, कुसितायि कुसिदायि इति रूपद्वयं भवति इति भावः। समीचीनम्। ततः अत एव आह कुसिदशब्दो ह्रस्वमध्यो न तु दीर्घमध्यः इति। एवं खलु? वृत्त्यादिषु तत्र कुसीद इति पाठः दृश्यते। वृषाकप्यग्निकुसिदकुसीदानामुदात्तः इत्युच्यते। परन्तु अत्र कुसिदशब्दः यः वर्तते सः ह्रस्वमध्यः एव वर्तते, दीर्घमध्यः नास्ति। नाम अत्र ईकारः नास्ति, इकारः एव वर्तते इति। एवं खलु? तत्र कारणम् उक्तं खलु? एवं खलु? तत्र इतः प्राक्तनपङ्क्तौ किमुक्तं? नाम ततो ङीष् ऐकाराश्चान्तादेशः स च भवन् आन्तर्याद् उदात्तः एव। नाम कः ऐकारादेशः? कुसिदशब्दयोः अपि उदात्त इत्यस्य नान्वयः इति वृत्त्यादिग्रन्थेषु स्थितम्। अस्तु। अत एव आह कुसिदशब्दः ह्रस्वमध्यः न तु दीर्घमध्यः इति। इदानीं दीर्घमध्यः अयं पाठः कुतः नास्ति इत्येतत्र अत्र विषये किञ्चित् खण्डनं वर्तते। किमुक्तं? दीर्घमध्यत्वे हि ह्रस्वान्ते नैव लघावन्ते उपरि उक्तं खलु, फिट्सूत्रमुक्तं खलु, लघावन्ते द्वयोश्च बफशो गुरुः इति। लघावन्ते इति मध्योदात्ततया शिष्टस्वरेण खलु, तेन मध्योदात्तत्वं भवति। तर्हि शिष्टस्वरः कीदृशः? तत्र ककारोत्तरवर्ती उकारः, दकारोत्तरवर्ती च अकारः। कथित दकारात् अकारस्य अनुदात्ततया, दकारात् परतः अकारः यः वर्तते सः अनुदात्तः भवति। तत्स्थाने ऐकारस्य अनुदात्ततया तत्स्थाने आयाकारस्य अनुदात्ततया
तत्त्वापत्या तन्निवृत्त्यर्थं तत्रापि उदात्तग्रहणस्य आवश्यकत्वात् उदाहृतवृत्त्यादिग्रन्थविरोधः स्पष्ट एव इति भावः इति। अत्र ग्रन्थविरोधः जायते। अत्र दीर्घः ईकारः कुसीद इत्यत्र अपेक्षितः वर्तते। नैव ह्रस्वः इकारः एव अत्र वर्तते इति भावः। अवगतं खलु? नाम तद् लघावन्ते द्वयोश्च बहवशो गुरुः इति अत्र अवगन्तव्यम्। तेन यदि अत्र लघुवन्ते अस्ति कुसीद इत्यत्र अकारः, मध्ये दीर्घः यदि अस्ति तर्हि एवं खलु? तर्हि मध्ये यः ईकारः वर्तते तस्य तु लघावन्ते द्वयोश्च बहवशो गुरुः इत्युक्तं। सः गुरुः कः भवति? तत्र अनुदात्तः उदात्तः भवति। उदात्तः भवति चेत् अनुदात्तं पदमेकवर्जम्। अन्ये ये अवशिष्टाः स्वराः ते तत्र अनुदात्ताः भविष्यन्ति। तदेव कथ्यते दकारात् अकारस्य अनुदात्ततया, तत्स्थाने ऐकारस्य अनुदात्ततया, तत्स्थाने आयाकारस्य अनुदात्तत्वापत्या तन्निवृत्त्यर्थं नाम तस्य निवृत्तिं कर्तुं तत्राप्युदात्तग्रहणस्य आवश्यकत्वात्। एवं खलु? तत्रापि उदात्तत्वं यथा न भवतु, नैव उदात्तग्रहणस्य नाम तन्निवृत्त्यर्थं नाम अनुदात्तत्वस्य निवृत्त्यर्थं उक्तं खलु? आयाकारस्य अनुदात्तत्वापत्या तन्निवृत्त्यर्थं तत्रापि उदात्तग्रहणस्य आवश्यकत्वात् उदाहृतवृत्त्यादिग्रन्थविरोधः स्पष्टः एव इति। ग्रन्थे वृत्तिग्रन्थस्य स्वकीयः एव विरोधः अत्र उत्पन्नः भवति इति उच्यते। नाम पूर्वं वृत्त्यादिग्रन्थे अत्र स्वयम् उक्तं वर्तते, नाम उदात्त इति न सम्बध्यते। ततः दीर्घं पाठं यदि स्वीकुर्वन्ति तदा तु प्राप्तस्य अनुदात्तत्वस्य उदात्तविधानं वक्तव्यं खलु तत्र। तदेव च भवन्तः तत्र वदन्तः सन्ति उदात्त इति न सम्बध्यते। न सम्बध्यते चेत् भवतां ग्रन्थस्य अन्तः विरोधः तत्र वर्तते खलु, अवान्तरविरोधः वर्तते। अतः ह्रस्वः एव इकारः अत्र स्वीक्रियताम् इति, कुसिद इत्येव स्वीक्रियताम्। यथा कुसित इत्यत्र उदात्तः नान्वेति तद्वत् अत्रापि सः नान्वेति इति कृत्वा। अतः वृत्तिग्रन्थपाठः दीर्घ ईकारयुक्तः अत्र यः श्रूयते सः न स्वीकर्तव्यः, तत्र अन्तर्विरोधः वर्तते इति भावः। समीचीनं। ततः तत्र एतावान् विशेषः अस्मिन् सूत्रे भवति। अत एव तद् मूले अतः कृत्वा एतद् वक्तुमेव मूले अपि उक्तवान् किं कुसितशब्दो ह्रस्वमध्यः न तु दीर्घमध्यः इति भवतु इति एतावान् कश्चन विशेषः अस्मिन् सूत्रे वर्तते। अधुना वयम् अग्रिमं सूत्रम् अत्र आरभामहे। अद्य किञ्चित् आरभामहे, अग्रे पठिष्यामः। अग्रिमे पाठे वस्तुतः पदच्छेदादिकं पश्यामः। मनोरौवा इत्यस्ति। प्रकृते मनोः इति एकं पदं भवति, षष्ठ्यन्तमिदं भवति। औ इति लुप्तप्रथमान्तं भवति, वा इति च अव्ययपदं भवति। ततः प्रकृते स्त्रियाम् अनुपसर्जनात् प्रातिपदिकात् प्रत्ययः परश्च इत्येते अधिकाराः अपि अनुवर्तन्ते। प्रकृते संख्याव्ययादेर्ङीप् इत्यतः ङीप् इति अनुवर्तते। व्याख्याता किं कथयति? ऐ च इति पूतक्रतोरै च इत्यतः ऐ च इति च अनुवर्तते। उदात्त इति च, उदात्त इति कुतः? वृषाकप्यग्नि इत्यादि सूत्रात् उदात्त इति अनुवर्तते। ङीप् इति च अनुवर्तते। एवं खलु? संख्याव्ययादेर्ङीप् इत्यतः ङीप् इति च अनुवर्तते। तदाह मनुशब्दस्येति सूत्रार्थम् अग्रिमपाठे चर्चयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च स्त्रीप्रत्ययप्रकरणस्यास्य अस्माकं क्रमे एषः त्रयोविंशतितमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।